रिपत्पाथोराशो तरिरपि नराणां प्रणमतां त्वदीयकामाक्षि ध्रुवमलघवग्निर्भवने मुनीनां ज्ञानाग्नेररणिरय मङ्ग्रीर्विजयते समस्तै संसेव्यः सततमपि कामाक्षि विभुधै स्तुतो गन्धर्वस्त्री सुललितविपञ्चीकलरवै भवत्या चिन्धानो भवगिरिकुलं बृम्बि तमो भवत्या चिन्तानो भवगिरिकुलं जृम्बिततततमोः बलद्रोही मातश्चरणपुरहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसहा। घनच्छायापूर्णं शुचिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिसिशिरमपि सी पद्मोदयकरं न मामकामाक्ष्या चरणमदिकाश्चर्यकरणम् कवीन्द्राणां प्रपञ्चं प्रपञ्चव्यापारप्रकटनकला प्रकटनकला अथ कुर्वन्नब्जं सनकभृगुमु कैर्मुनिजनै नमस्य कामाक्ष्या चरणपरमेस्ति विजयते भवत्याः कामाक्षि स्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचिः

परं रेकारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षी द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपो गृहीत्वा यथार्ढ्यं निगमवचसां देशिककृपा कटाक्षात्कज्योतिष्यमितममताबन्द तमसः यतन्ते कामाक्षि प्रतिदिवसमन्त्र द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजना स्मरणसमये त्वच्चरणयो भ्रमन्दं दक्ष्म्या भृद्घु मघुमितसिन्धुप्रतिभटाः प्रसन्ना कामाक्षी प्रसभमधरस्पन्दनकला विभान्तिस्वच्छन्दं प्रकृतिपरिपक् क्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवादः कर्तुं किमिव यतते केलिगमने भवस्त्यैवानन्दं विदधदपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यत् यलसगतिवार्ता स्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलं ते पदयुगं किरीटैः तं कथमिव सुरोघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचनिसिते मनोरङ्गे मत्के जननी परागव्या सङ्घा सरसमृदुसञ्चारसुभगा मनोज्ञा कामा प्रकटयतु नास्य प्रकरणम् रणन्मञ्जीरा ते चरणयुगलीनर् कवधूः परिष्कुर्वन्मातः पशुपतिकपद्धं च विषमे पराचां हृत्पद्मं परमफणितीनां च मकुटं परस्ते पादोऽयं परिहरतु कामाक्षि ममताः पराधीनत्वं मे परिमु षितपातो च महिमा प्रसूनैः सम्पर्कादमरतरुणि कुन्तलभवैः रभीष्ठानां दानादनिशमपि कामाक्षि नमतां स्वसङ्घात्कङ्घेलिप्रसवजनकत्वेन च त्रिधा दत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेनव्यतिकरभयात्पालयति यो विनिक्षिप्तं स्वस्मिन्मणिजनमनोर न मनीषं सततमपि कामाक्षितरसा किमेवं पादोऽसौ किसलयरुचिं रोचयति ते सदा स्वाधुंकारं विषयलहरीशालिकणिकां समास्वाध्यश्रान्तं हृदयसु का जननी जननिमे कृपा जाले पाले क्षणमहिषी कामाक्षीर भसा गृही गृहीत्वा रुंदी धा चरण युगली पंचर दुनानं कामाक्षि स्मरणलवमात्रेण जडिमः ज्वरप्रौढिं गूढस्थितिनिगमनैकुञ्च नैकुञ्चकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः स्थिरादन्विश्यां तस् तव चरणसिद्धौषधमिदं रणन्मञ्चीराभ्यां ललितगमनाभ्यां सुकृतीनां मनो वास्तव्याख्याव्याभ्यां मथिततिमिराभ्यां न खरु च निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततम् नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सरागे राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमदनजनानां परिषधा मनो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहर रमतां शिवे संवित्सासैः सशि प्रियतमे स नैर्गत्या गत्या, गत्या जितुरवरेभे गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगले सदा बद्धुं चित्त प्रमदकरीयूतं दृढतरं यशस्सूते मातर्मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां प्रासगन्धिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्या प्रणति परिपाति चरणयोः मणीषां MAHENDRIN ककुभवमिविते कामपि दशाम् प्रथत्ते कामाक्ष्या चरण तरुणादित्य किरणः यधीये द्रुतरसमद ध्रुतरसमदमरन्ता कवयतां परिपाकं दत्ते परिमलवती सूक्तिनलिनी पुरा मारारातिः पुरमजयदम्बस्तव प्रसन्नायां सत्यां त्वयि तु हि न शैलेन्द्रतनये अतस्ते कामाक्षि स्फुरतु तरसा काल समये समायाते मातर्ममनसि पादाब्ज युगलम् मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिवृढे जनानामानन्दं जननि प्र प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलाम् इदं यः कामाक्षाश्चरणनलिनस् तोत्र शतकं जपे नित्यं भक्त्या निखिलजगदालादजनकं सवे सवि स्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्या भोगान् परिणमति चिद्रूपकलया कृष्णार्पणं मम गुरुरूपिणी माता लललितापरमेश्वरी पादारविन्दं पादानसमर्पयामि